नमो नमः। इदानीं प्रौढमनोरमा ग्रन्थस्य इको गुणवृद्धि सूत्रस्य आलोचना उपक्रमे अस्मि। इतः प्राक् अपि अस्य सूत्रस्य व्याख्यानं स्वबुद्ध्या प्रतिपादितं। तत्र यः अवशेषभागः तस्य इदानीं व्याख्यानं क्रियते। अत्र तु नव्यैः वैयाकरणैः स्वीक्रियते लक्षणया यदि आश्रयणं भवेत् तथा गौरवं स्यात्। तत्र कारणं वर्तते यत् इको गुणवृद्धि न धातु लोपार्ध धातुके किङिति च अनया रीत्या सूत्रस्य पाठः अष्टाध्यायी ग्रन्थे वर्तते। इको गुणवृद्धि अस्मिन् सूत्रे गुण शब्दस्य अनुवर्तनम् अदेङ्गुणः सूत्रात् भवति। वृद्धि शब्दस्य अनुवर्तनं वृद्धिरादैः सूत्रात् भवति। तर्हि अनुवर्तनरूपात्मकौ इमौ गुणवृद्धि शब्दौ तु व्याख्यानवशात् प्रयोजकवाचकौ स्तः। तस्मात् गुणपदावच्छिन्न विधेयता प्रयोजक गुणशब्द, वृद्धिपदावच्छिन्न विधेयता प्रयोजक अयं वृद्धि शब्दः। अर्थात् गुणशब्देन विहितः यः गुणः वा वृद्धिशब्देन या विहिता वृद्धिः अस्यार्थस्य प्रतीतिर्भवति। परन्तु न धातुलोपार्ध धातुके अस्मिन्नपि सूत्रे वृद्धि गुणयोः ग्रहणं जायेते। तस्मात् एकस्मिन् स्थले प्रयोजक रूपेण ग्रहणम्, अपरस्मिन् स्थले भिन्न रूपेण ग्रहणं, तर्हि तु अत्र योगपद्येन वृत्तिद्वयस्य प्रकल्पनं करणं तु गौरमेव भवति। अतः त्यजादि नामः दिवाओत् अस्मिन् स्थले तु गुणशब्देन विहिता च गुणः एतादृशः अर्थः एव तु युक्त संगतम् न तावत् लक्षणया अर्थकरणं युक्तम् इति तु अभिप्रायः वर्तते। अनन्तरं
स्वयं ग्रंथकारेण मूले उद्यते तत्षष्ठ्यन्तम् इति। अर्थात इकः यत् पदं तत्पदं तु षष्ठ्यन्तं षष्ठी विभक्तौ वर्तते प्रथमान्तं वा प्रथमा विभक्तौ वा। षष्ठ्यन्तं सूत्रे षष्ठ्यन्तस्य अनुकरणात् शब्दस्वरूपपरतया नपुंसकत्वात् सोर्लुक् इति भावः। अर्थात षष्ठ्यन्तानुकरणात्मकम् इदं प्रथमान्तं पदं वर्तते। पदमिदं प्रथमान्तम् एव, किन्तु अर्थदृष्ट्या षष्ठ्यर्थस्य प्रतीतिः। तस्मात् षष्ठ्यन्तानुकरणात्मक प्रथमान्तम् इति। कथं तर्हि इको गुणवृद्धि इको कथं भविष्यति, कथं वा भवति? तस्मिन् निराकरणे स्वकीयं मतम् उपस्थापयन् कथयति आचार्यः यत् इकस् इति शब्दात् इकस् इति शब्दात् प्रथमैकवचने इकः इति पदम्। कथम्? इकस् शब्दात् सुविभक्तौ स्वमोर्नपुंसकात् इत्यनेन सु इत्यस्य लोपे इकस् इति सस्य ऋत्वे सति ऋत्वे विसर्गे च सति इका इति। नपुंसक परकोऽयं शब्दः अस्य विश्लेषणं शब्दरत्ने उपलभ्यते। तत्र यत् विश्लेषणं दृश्यते तस्य विश्लेषणम् अनन्तरं करिष्यामि। पदमिति तच्च संभवति समानाधिकरण्ये इगन्तस्याङ्गस्य इत्यादि क्रमेण संबध्यते। तच्च संभवति समानाधिकरण्ये, यतोहि इकः यदि प्रथमान्तं भवेत् तस्मात् तु तेनैव तावत् समानाधिकरण्यं सिद्ध्यति। यतोहि इक् इति पदेन साकं पदस्य तु अन्वयो भवति। व्यधिकरणे यदि भवेत् तर्हि अर्थे तु भिन्नत्वं भविष्यति। तस्मात् समानाधिकरण्ये इगन्तस्य अङ्गस्य इत्यादि क्रमेण संबध्यते। तस्मात् मिदेर्गुणः मृजेर्वृद्धि इत्यादौ तु समानाधिकरण्य असंभवात् मितिमृज्यो अवयवस्य इक् इति संबध्यते। मिदेर्गुण यदि समानाधिकरण्यस्याभावो भवेत् तथा सति मिदेर्गुण मृजेर्वृद्धि
अत्र तु मिति इत्यस्य अन्त्ये इक इत्यस्य अभावो दृश्यते, तथैव मृज इत्यस्य स्थलेपि। तर्हि सूत्राणां वैयर्थापत्तिः स्यात्। सूत्राणां वैयर्थापत्तेः निराकरणाय उक्तरीत्या व्याख्यानं युक्तम् इति तु आचार्यस्य अभिप्रायः वर्तते। शब्दरत्नेपि अनया रीत्या एव तावत् दृश्यते। किं यत् सोर्लुकी इति, सोर्लुक् इति समूर्नपुंसकात् इत्यनेन नपुंसकत्वात् इकस् इति शब्दात् सोर्लुक् इति सुप्रत्ययस्य लुक् भवति। तस्मात् अत एव दीर्घोनेति भावः। अत्वसन्तस्य च धातुः इत्यनेन सर्वनामस्थान अभाववशात् अत्र न दीर्घो भवति, तस्मात् इक इति। तच्च इति पदञ्च इत्यर्थः। अनेन अत्र सूत्रे पदोपस्थिति पक्ष इति सूचयति। इक इति पदस्य एव उपस्थितिः यदा भवेत् तम् अर्थमेव व्याख्यानात् सूचयति, अयम् अभिप्रायः वर्तते। अचोयेति और गुणा इत्यादौ तु नस्या प्रवृत्ति। अचोयेति अचाम मध्ये जोन अजंतांगस्य वृद्धि स्यात् इति अणिति प्रत्यये परे उवर्णान्तस्य गुणस्य अस्मिन् स्थले अस्य इको गुणवृद्धि सूत्रस्य न प्रवृत्ति जायते। तत्र तु यत् कारणम् अत्र विहितं वर्तते तत्तु मीमांसायाः एकः नियमः। जानीमः यत् श्रुति लिंग वाक्य प्रकरण स्थान समाख्यानां समवाये पार दौर्बल्यम अर्थ विप्रकर्षणात् एतादृशः एकः नियमः मीमांसा ग्रंथे वर्तते। अस्य न्यायस्य अभिप्रायः यत् उत्तरोत्तरतः पूर्वशास्त्रं बलीयान्, अर्थात लिंगतः श्रुति बलवान, वाक्यतः लिंग बलवान, प्रकरणतः वाक्य बलवान। अनया रीत्या तु भवति। तस्मात् अत्रापि लिंगतः श्रुति बलवान। साक्षात् अत्र सूत्रे नैव विधानं वर्तते, तस्मात् सूत्र विधान सामर्थ्यात् अयं नियमः
अर्थात इको गुण वृद्धि नियम अचोञ्यति और गुण इत्यादि स्थले न घटते इति भावः। तत्र अपरमपि कारणं वर्तते। अचोञ्यति तत् वा और गुणः आदिषु स्थलेषु दृश्यते जत यथा अचोञ्यति अत्र अच् इत्यस्य उल्लेखः वर्तते। तथैव और गुण इत्यतः उकारस्य अर्थात अच् अंगस्य वृद्धिः उवर्णान्तस्य उवर्णः अन्ते वर्तते तस्य गुणः तर्हि तु अस्मिन् स्थले इको गुणवृद्धि सूत्रस्य न प्रवृत्तिः भवति। सार्वधातुकार्धातुकयो इत्यादौ तु तदुपस्थितिं विना स्थानीय आकांक्षा शान्त्यभावेन बोध एव नेति विशेषः। परंतु सार्वधातुकार्धातुकयो सूत्र प्रवृत्ति स्थले इको गुण वृद्धि सूत्रं विना सूत्र नियमं विना कार्यस्य सिद्धिरेव न तावत् जायते। अस्य गुणः इकः इत्यस्य तस्मात् सार्वधातुकार्धातुकयोः स्थाने अस्य सूत्रस्य प्रयोजनम् आवश्यकमेव। एवंच पदश्रुति निमित्त एषा पदैकवाक्यतया अन्वयवती अंतरंगा। एवंच पदश्रुति निमित्ति एषा पदैकवाक्यतया अन्वयवती अंतरंगा। यत्र तु अल्पापेक्षायाः प्राबल्यं भवति तत्तु अंतरंगशास्त्रम् अर्थात अल्पापेक्षा यत्र भवति तत्तु अंतरंगम तद्भिन्नं बहिरंगम इति तु शास्त्रकारेणैव प्रचोदितं प्रकल्पितं। स्थानषष्ठित्व निर्णये उपस्थित अलोन्त्य परिभाषा अन्त्यस्य गुणव्यावृत्तये वाक्यैक्यवाक्यतया अन्वय इति बहिरंगा सा। अर्थात स्थानषष्ठित्व निर्णये इको गुणवृद्धि सूत्रेण यह नियमः क्रियते स नियमः स्थानषष्ठी रूपात्मकः। परंच अलोन्त्यस्य इत्यनेन यह नियमः जायते स तु अंत्य अंगस्य वा भवतु नास्ति यतोहि तत्र तु जोगपद्यं वर्तते। तस्मादेव तावत् उच्यते यत् अलोन्त्य परिभाषाया अन्त्यस्य गुणव्यावृत्तये अर्थात अलोन्त्यस्य इति सूत्रेण यः नियमः विहितः वर्तते तं नियमं व्यावृत्तये वाक्यैक्यवाक्यतया अन्वय इति बहिरंगा सा। तदाह इगन्तांगस्य इति।
मृज्यो अवयवस्य इति। एवं च स्थानषष्ठित्वाभावनिर्णयेन अलोन्त्य इत्यस्य प्रवृत्तिरेव नेति भावः। स्थानषष्ठित्वाभावनिर्णयेन अलोन्त्यस्य अर्थात अत्र तु सार्वधातुकार्धधातुकयोः सूत्रप्रवृत्तिस्थले एकः प्रश्नः आयाति। तत् सार्वधातुकार्धधातुकयोः सार्वधातु परे भवतु अर्धातु प्रत्यय वा परे भवतु तर्हि गुणो भवति। तो तत्र तु गुणः कस्य भवतु इति तु प्रश्नः। यदि अङ्गस्य अधिकारः भवेत् अंगस्य गुणः तर्हि अंगे तु भवितुमर्हति, व्यञ्जनः अपि वर्णो भवितुमर्हति। तर्हि हलि वर्णस्य तु गुणकरणं नास्ति सम्भवः। तस्मात् किं भवति तत्र तु इक् अंगस्यैव यथा गुणः स्यात्, तस्मात् अत्र तु प्रयोजनम् इति तु भावः। गुणपदश्रुतिनिमित्ता एषा परिभाषा। अर्थात गुणपदश्रुति निमित्ता इयं परिभाषा एतदर्थम् उच्यते यत् अनेन सूत्रेण विधिसूत्रस्य एकवाक्यत्वं भवति। एकवाक्यत्वानन्तरमेव अलोन्त्य सूत्राणां तु बोधो भवति। तदर्थम् उक्तं यत् अत्र तु परिभाषा सूत्रेण विधिसूत्रस्य वाक्यैक्यत्वं सिद्ध्यति। तस्मात् अत्र तु अंतरंगम यत्र तु वाक्यैक्यत्वानन्तरम् अलोन्त्य परिभाषायाः ज्ञानं जायते, तत्तु बहिरंगम् इति तु भावः वर्तते। अनन्तरं यत्तु इत्यादिना पुनः प्राचीनानां या अवधारणा अत्र तां धारणां प्रति स्वकीयम् औदासीन्यं प्रकटयति आचार्यः। तत् इक एव स्थाने स्तः इति प्राचा व्याख्यातम्। अर्थात इक एव स्थाने स्तः गुणवृद्धि तद्न। पुनः यच्च तत्टीकाकृतोक्तम् अनियम प्रसंगे नियमार्थम इदम इत्यादि तत्सर्वं भाष्य विरोधात् उपेक्ष्यम्। अत्र यत् प्राचीनानां वैयाकरणानां मतं वर्तते, अर्थात तच्छेषपक्षं
तं प्रति औदासीन्यम् अत्र प्रकटयति। अर्थात इक एव स्थाने स्तः इक एव स्थाने गुण वृद्धिरपि तत्र तु अलोन्त्य परिभाषया अन्त्यस्य अन्त्य इकः अनन्त्य इको वा स्थाने किं भवति तत् इक इत्यस्यापि अनिक इत्यस्यापि तर्हि तच्छेषपक्षस्य समर्थनं कृत्वा प्राचीनैः उच्यते यत् आदौ स्थान अंतरंग बहिरंग माध्यमेन प्रक्रियया विधिशास्त्रेण साकम् इक इत्यस्य अन्वयः अनन्तरं तेन अलोन्त्यस्य स्थले प्रवृत्तिः इति तु तच्छेषपक्षः। अस्मिन् पक्षे न अभिरुचिः वर्तते भट्टोजी दीक्षितस्य सः कथयति यत् अत्र विशेष्य विशेषण भावरूपेण तच्छेषपक्षस्य समर्थने वैयाकरणानां प्राचीनां जन्मतं तं मतं नोजुक्तं तत्र प्रमाणरूपेण भाष्यक वचनम् उद्धृत्य अत्रोपेक्ष्यते। आदौ पदोपस्थितेः ज्ञानम् आवश्यकम् अनन्तरं कार्ये प्रवृत्तिः। एतादृशः सम्बन्धः अस्मिन् स्थले करणीयः इति तु भट्टोजी दीक्षितस्य आशयः वर्तते। शब्दरत्नेऽपि उच्यते नियमार्थम् इदं। किं नियमार्थम् इदं वर्तते? तो तत्तद्विधायकैः विहितयोः गुणविध्योः अर्थात जेन जेन सूत्रेण गुण विहितः जेन सूत्रेण वा वृद्धि विहिता तस्मिन् स्थले अलोन्त्यस्य इति वत् इदमपि स्थानि नियमार्थम् इति तदाशयः। संपूर्णस्थले अलोन्त्यस्य इति वत् इदमपि यथा अलोन्त्यस्य इत्यनेन साकम् अंगस्य तावत् अन्वयो भवति वाक्यकत्वं स्वीकरणानन्तरमेव तावत् कार्यं सिद्ध्यति तथैव अत्रापि स्थाने नियमार्थम् इति तदाशयः। द्वयो नियमयोः सार्वधातुक इत्यादौ अविरोधेन
इगरूपस्य अन्त्यस्य इत्यर्थ्यो वाच्य अनन्त्यस्य इति वा। तथा मया प्राय उक्तं तत् अन्त्य इकः अनन्त्य इकः वा इक इत्यस्य अनिक इत्यस्य वा प्राचीन वैयाकरणानां जनमतं वर्तते तदेव। तस्मिन् पक्षे एव तावत् इदानीं कथयति शब्दरत्नकारः। उभयथापि द्वयोर्विशेष्य विशेषणभावात् भावसत्वात् तच्छेष पक्षे पर्यवसानम् अर्थात तच्छेष पक्षम तावत् समर्थयति प्राचीनैः सतु न तावत् अत्र निश्चितार्थस्य वाचको वर्तते। स अलोन्त्यस्य इति नियमः शेषः विशेषणस्य इति तदर्थः तस्य अलोन्त्यस्य इत्यस्य विशेषणम् इति वा। एवञ्च मिदिर्गुण इत्यादौ परस्पर विरोधात् अनयोस्त्यागे सर्वादेश गुणापत्या तद्विरोध इति भावः तदा तच्छेष पक्षम इति। अर्थात उभयोः वाक्यैकत्वं स्वीकृत्य यथा कार्यम अंतरंगम बहिरंग माध्यमेन भवति तमेव तावत् अत्र सूचयति यत् अनया रीत्या तु न प्रतीयते यत् सम्यक् कार्यं भवति। दूषणोद्धारस्तु इति मिदे इत्यत्र मिदे इर्मिदि तस्येति व्याख्यानात्र दोषः पुगन्त इत्यत्र उक्यन्तो लघ्वी उपधा इति व्याख्येयं भाष्योक्त दूषणोद्धारस्तु इत्यर्थः न च यापयति क्षमापयति इत्यादो दोषः गुणे कृते वृद्ध्या रूपशुद्धे। एवं अत्र तु शब्दरत्नकारः स्वकीय व्याख्याने ग्रंथकारस्यैव तावत् समर्थनं करोति तत्तु स्वाभाविकमपि ग्रंथस्यैव व्याख्यानं भवति न तु भाष्य व्याख्यानं चलति न तु नागेशस्य व्याख्यानं चलति। तस्मात् अत्र तु एवं कथितुं शक्यते यत् इक् पदेन अंग संबंधी जा इक् अंग संबंधिनः इक् इत्यस्य अन्त्येन अंग संबंधी अनन्त्यस्य यथा व्यावृत्तिर्भवेत् एवमपि। पुनः अस्ति एकः प्रश्नः यत् तच्छेष पक्षः तच्छेष एकः शब्दः एकं वा पदं तच्छेष अस्य पदस्य का अर्थः सशेषः विशेषणम् अस्य इति तच्छेषः सशेषः विशेषणम् अस्य इति तच्छेषः अत्र बहुव्रीहिः वर्तते। पुनः वा तस्य अर्थात अलोन्त्य इत्यस्य शेषः विशेषणं तच्छेषः अत्र तु षष्ठी तत्पुरुषः। तर्हि सशेषः विशेषणम् अस्य इति तच्छेषः अस्यां व्युत्पत्तौ सः इति शब्देन किं ज्ञायते अयं सः शब्दः कम् अर्थं सूचयति तर्हि स इत्यनेन अलोन्त्यस्य अलोन्त्यं सूचयति।
अर्थात अलोन्त्य नियमः विशेषण रूपेण वर्तते, विशेष्य रूपेण गुणवृद्धि इति। सशेषः अर्थात अलोन्त्य विशेषणम अस्ति, अलोन्त्य नियमः विशेषणम अस्य अर्थात इको गुणवृद्धि इत्यस्य इति तु तच्छेष पक्षः। बहुब्रीहि समासस्थले एतादृशः अर्थः भवति। पुनश्च षष्ठी तत्पुरुषस्थले तस्य अर्थात अलोन्त्य इत्यस्य अलोन्त्य सूत्रेण नियमः जायते, तस्य विशेषण रूपेण जः नियमः अर्थात विशेष्य भावः अत्र विशेष रूपेण अलोन्त्यः वर्तते। अलोन्त्यस्य यद् विशेषणं स तु तच्छेषः। अत्र तु यदा मिदेर्गुणः अत्र तु विशेष अलोन्त्यस्य विशेषणं भवति। अनया रीत्या तच्छेषपक्षस्य समर्थनं दृश्यते। तच्छेषपक्षे स्वकीयं भावं प्रकटयन् आचार्यः कथयति यत् भाष्यकारस्य तच्छेषपक्षे नास्ति अभिरुचिः, तस्मात् भाष्यकारेण तच्छेषपक्षं खंडितम्। खंडनं भाष्यकारेण तच्छेषपक्षः न आद्रियते। खंडनं क्रियते। तत्र तु यानि कारणानि सन्ति तानि कारणानि स्वकीये शब्दकौस्तुभे भट्टोजी दीक्षितेन तावत् उपस्थापितम्। बहवः दोषाः तच्छेषपक्षे सन्ति। तथा मिदेर्गुणः सूत्रे अन्त्य इक् मिदेर्गुणः इत्यनेन मिद् धातोः गुणः विधीयते। तर्हि मिद् धातोः अन्त्यः दकारः, तर्हि अत्र अन्त्य इकाभावः वर्तते। उभयोः सामंजस्यं कथं सिद्ध्येत्? तत्र तु अनन्त्यस्य प्रकल्पनम् आवश्यकम्। मृजर्वृद्धिः अत्रापि उक्तरीत्यैव। उगन्तलघुपथस्थले तो पुक अन्ते अस्ति, लघु उपधायां वा अस्ति, तत्रापि एतादृशी एव स्थितिः वर्तते। अतः तच्छेषपक्षं न स्वीकरणीयम् इति तु भट्टोजी दीक्षितस्य आशयः वर्तते। अनन्तरम् अनया रीत्या एव तावत् बहूनि कारणानि तच्छेषपक्षस्य खण्डने भट्टोजी दीक्षितेन तावत् उपस्थापितानि शब्दकौस्तुभे। अत्र तु संक्षेपेणैव तावत् उक्तं यत् तच्छेषपक्षस्य
ग्रहणं भाष्यकारेणापि तावत् न स्वीक्रियते, तदर्थं तु भाष्यकारवचनम् उद्धृत्यैव स्वीकृत्यैव तच्छेषपक्षस्य ग्रहणं न युक्तं, तस्मात् प्राचीनानां मतं न युक्तं। यद्यपि कार्ये तु व्याघातो न भवति, तच्छेषपक्षस्य समर्थनं कुर्वद्भिः प्राचीनैः वैयाकरणैः अपि यथा कार्यं क्रियते तथैव तावत् तच्छेषपक्षं दूषित रूपेण स्वीकुर्वतां भट्टोजी दीक्षितेनापि, किन्तु कार्यस्य स्थले नास्ति विसंगतिः, किन्तु सैद्धान्तिकरीत्या अत्र तु विसंगतिः वर्तते। एतादृशः अभिप्रायः शास्त्रकारस्य वर्तते। अद्य अत्रैव तावत् स्थास्यति। अत्रैव अद्य तावत् विरमामि। पुनः अपरस्मिन् दिने मृचोन्त्यात् परः सूत्रात् भविष्यति। धन्यवादः।